नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशश्मिरोऽवतु प्राणेश प्राणनिलयः प्राणान् रक्षितो मे हरि। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमपायाद्येहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गां भजनीरीश्वरः पालायन्नां सदा कर्म साफल्यं न प्रयच्छुत। एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातपटे नित्यं मृत्युं तरति निर्भया मृत्युं तरति निर्भया मृत्युं तरति निर्भया इति मार्कण्डेयकृत श्री वेङ्कटेश्वर वज्रकवचं सम्पूर्णम्।